श्री गुरुभ्यो नमः श्रीमात्रे नमः सदा बाल रूपापि विघ्नात्रिहन्त्रि महातन्ति वक्त्रापि पञ्चाश्यमान्या विदीन्द्राधिमृग्या गणेशापि तामे विदग्धां श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि शार्थं न जानामि पत्यं न जानामि कथ्यम् चिते का शटास्या हृदुत्योदते मे मुखानि सहन्ते किरश्चाभिचित्रम् मयूरातिरूटं महावाक्यकूटं मनोहारिते मनोहारिदेहं महच्चित्तकेयं महीदेवदेवं महावेदभावं महादेशबालं भजे लोकपालम् यता सन्निधानं कथा मानवामि भवाम्बोधिपारं कथास्ते तथैव इति व्यज्ञयन् सिन्धुतीरेय आस्ते यता तमीटे पवित्रं पराशक्तिपुत्रं यताप्ते स्तरङ्गालयं यान्ति तुङ्गा तथैवापतः सन्नितौ सेवतामि इति ोर्मिटङ्क्ति नृणां दर्शयन्तं सदा पावमय हृदसहूजे कुहं तम् किरौ मन्निवासे नराये स्थिरूटा तथा पर्वते राजते स्थिरूटा इतीव ब्रुवन् कन्दशैलातिरूटा स देवो मुते मे सदा षण्मुखोऽस्तु महाबोधितीरे महापापचोरे मुनीन्द्रानुकूले सुकन्ताख्यशैले गुहायां वसन्तं स्वपासा वसन्तं जनातिं हरन्तं श्रयो मोगुहं तम् लसत्स्वर्णकेहे नृणां कामदोहे सुमस्तोमसञ्चन्न माणिक्यमञ्चे समुद्य सहस्रार्घतुल्य प्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणतमस्के मञ्जुलेद्यन्तशूने मनोहारि लावण्यपीयूषपर्णे मनःषट्पतो मे पवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णापदिव्यां परैर्पासमाना वनत्किङ्किणी मे कलाशोभमाना वसत्ते मट्टेन विद्योतमाना कटिम्बावये स्कन्दे दीप्यमाना पुलिन्देशकन्या कनाभोगतुङ्गा स्तनालिङ्गनाशक्त काश्मीररागं नमस्यां यहं तारका ते तवोर स्वपक्तावने सर्वदा सानुरागम् वितौ कृप्ततण्डान् स्वलीलातृताण्डान् निरस्ते पशुण्डान् द्विषत्कालतण्डान् हतेन्द्रारिषण्टान् जगत्रान्हशौण्डान् सता ते प्रचण्डान् श्रये बाहुतण्डान् सदा शारदा षण्मृगाङ्काय स्युः समुद्यन्त एव स्थिताश्चेत् समन्तात् सता पूर्णबिम्बा कलङ्कैश्च हीना तथा त्वन्मुखानां भ्रुवे स्कन्दसाम्यम् स्फुरन्मन्तहासैः सहंसानि सञ्चत् कटाक्षावली भृङ्गसङ्कोज्ज्वलानि सुतास्यन्ति बिम्बाधरानीश्य सूनो तवालोकये षण्मुगाम्भोरुहाणि विशालेषु कर्णान्तदीर्घेष्वलजस्रं तयास्यन्ति श्रुत्वा तयास्यन्ति श्रुत्वा
त्वातसश्वीक्षणेषु मयि षत्कटाक्षसुकृत्पादितश्चेत् भवेत्तया शीलकानां महानि सुधाङ्गोद्भवो मे सुजीवेति षत्का चबन्मन्त्रमीशो मुता जिक्रते या जगत्पारभृत्यो जगन्नाथदेव्यः किरीडोज्वलेभ्यो नमो मस्तकेभ्य स्फुरत्रत्नकेयूरहाराभिरामः शलत्कुण्डलश्रीलसत्कण्ठभागः कटौ पीतवासाग्करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेदि हस्तान् प्रसार्य वयत्यादरा शङ्करे मातुरङ्गा समुत्पत्य तातं शयन्तं कुमारं हराश्लिष्टकात्रं भजे बालमूर्तिम् कुमारेश सूनो गुहस्कन्दसेना पते शक्तिपाणे मयूरादिरूढ पुलिन्दात्मजा कान्त भक्तातिहारिन् प्रपोतारकारे सता रक्ष मां त्वम् प्रशान्तेन्द्रिये नष्टसज्ञे विचेष्टे कपोत्कारि वक्त्रे पयोत्कम्बिकात्रे प्रयाणोन्मुखे मय्यनादे ददानीं कृतम् मे दयालो भवाग्रे गुहत्वम् कृतान्तस्य दूतेषु चण्डेषु कोपात् तहश्चिन्ति बिन्दीति मां तर्जयत्सु मयूरं समारुह्य मापैरिति त्वं पुरःशक्तिपाणिर्ममायाहि शीघ्रम् प्रणम्या सकृत्पातयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम् न वक्तुं क्षमोऽहं तदानीं कृपाप्ते न कार्यान्तकाले मना कप्युपेक्षा सहस्राण्डभोक्ता त्वया सूरनामा हतस्तारकः सिंहभक्तश्च दैत्य ममान्तर्हृदिस्थं मनःक्लेशमेकं नहंसि प्रभो न किं करोमि क्वयामि अहं सर्वथा दुःखपारावसन्तो भवान् दीनबन्धुस्त्वतन्यं न याशे भवभक्तिरोतं सदा क्लुप्तपादम् ममातिं धृतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठक्षयाश्च प्रमेह ज्वरोन्मादकुल्मादिरोहान्महान्त पिशाशाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात् तारकारे त्वतन्ते ऋषिस्कन्दमूर्ति श्रुतौ स्कन्दकीर्ति मुखे मे पवित्रं सतातश्चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावा मुनीनामुताहो नृणां भक्तिबाजामपीष्टप्रदा सन्ति सर्वत्र देव नृणामन्त्यजानाम् नृणामन्त्यजानामपि स्वार्थदाने गुहाद्वैत् गुहातैत्वद मन्यं न जाने जजाने कळत्रं सुधा बन्धुवर्गपसूर्वा नरो वात नारी गृहे ये मदीय यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमारा मृका पक्षिणोतं शका ये चतुष्टा तथा व्यातयोपातका ये मतङ्के भवशक्तितीक्ष्णाग्रभिन्ने सत्सुदूरे विनश्यन्तु तेषु नितक्रौ च शैलः जनित्री प्रीताश स्वपुत्रा परातं सहेते न किं देवशेनादिनाथ अहं चातिबालो भवान् लोकदात क्षमस्वापरातं समस्तं महेश नमः केकिने शक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः चिन्तवे सिन्तु देशाय तुभ्यं पुनः स्कन्दमूर्ते नमस्ते नमोस्तु
जयानंद भूमन जया पारदामन जया मोघ कीर्ते जयानंद मूर्ते जयानंद सिंधु जया शेष बंधो जय त्वं सदा मुक्ति दानेश सूनो भुजंगाख्य वृत्ते न क्लृप्तं स्तवम्य पठेत् भक्ति युक्तो गुहं संप्रणम्य सुपुत्रान् कलत्रं धनं दीर्घमायुः लपेत् स्कन्दसायुज्य मन्देन रसः श्री गुरुभ्यो नमः श्रीमते नमः।